माम्नायमधिगम्य महेश्वरात् कृच्छ्रं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः नमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि नित्यम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टुपसङ्ख्यानवति शुद्धगणविवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिर्वृत्तियं काचिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। सर्वेभ्यः पुनः राम राम राम। गतकक्षायाम् अस्माभिः ऐवुण्यति सूत्रमधिकृत्य अधीतम्। इदानीं व्याकरणशास्त्रस्य प्रत्याहारसूत्रेषु विद्यमानं द्वितीयं सूत्रं ऋलृक् इति सूत्रं सम्पठामः। दृश्यते वा? आम् आम् दृश्यते। दृश्यते वा ऋलृक् इति? इदानीं ऋलृक् इति सूत्रस्य विषये किञ्चित् वक्तव्यं। किमिदम् इति चेत् अत्र वर्णद्वयमधिकृत्य एकं सूत्रं कृतं। पूर्वस्मिन् सूत्रे अ इ उ इति त्रयाणां वर्णानाम् एकस्मिन् सूत्रे समाहारः कृतः आसीत्। इदानीं वर्णद्वयमधिकृत्य एकं सूत्रं रचितं सूत्रकारेण अथवा महेश्वरेण ऋ लृ इति। एतौ वर्णौ उपदिश्य किं करोति सूत्रकारः? अन्ते ककारम् इतं करोति। ऋ लृ इति एतौ वर्णौ उपदिश्य पूर्वान् अन्ते ककारम् इतं करोति। किमर्थं? प्रत्याहारार्थम्। एवं ककारेण प्रत्याहारः यथा स्यात् इत्येवमर्थं तत्र क इति प्रत्याहारार्थम् अनुबन्धं करोति। तस्य ककारस्य कैः वर्णैः सह प्रत्याहारः भवन्ति इति चेत् तस्य ग्रहणं भवति त्रिभिः। एकः तावत् अकस्सवर्णे दीर्घः इति अकारेण, द्वितीयः इको गुणवृद्धि इति इकारेण इक् इति प्रत्याहारः, तृतीयः उक् इति उकारेण, एकं निमिषम्, उक् इति उकारेण प्रत्याहारः क्रियते। एवं च ककारेण अनुबन्धेन त्रयः प्रत्याहाराः सम्भाव्यन्ते। अक् इक् उक् इति। ऋक् लृक् इत्यपि प्रत्याहाराः भवन्ति वा? इत्यपि प्रत्याहारो भवतः वा इति चेत् ऋक् लृक् इति प्रत्याहारो न स्तः। कुतः? अनभिधानात्। ऋक् इति प्रत्याहारं नैव शास्ति कुत्रापि। एवमेव लृक् इत्यपि प्रत्याहारं नैव करोति। यदि ऋक् लृक् इति प्रत्याहारं वक्तव्यं चेत् तत्र ऋ इत्येव वदति सः। ऋलृवर्णयोः यत्र समावेशः इष्टः तत्र ऋ इत्येव वदति। कुतः? ऋ इत्यस्य वर्णस्य अर्थः कः इति चेत् तस्य सवर्णाः तस्मिन्नेव सवर्णे लृकारोपि समायाति। एवं खलु? ऋलृवर्णयोः मिथः सावर्णं वाच्यम् इति तत्र तुल्यास्य प्रयत्नं सवर्णम् इत्यस्मिन् सूत्रे एकं वार्तिकं वर्तते, यत्र ऋकारलृकारयोर्मध्ये स्थानभेदे सत्यपि तत्र सावर्ण्यं वक्तव्यम् इति वाचनिकं सावर्ण्यं तत्र उक्तं भाष्यकारेण। एवं च यत्र यत्र ऋलृवर्णयोः ग्रहणम् इष्टं भवति सूत्रकारस्य तत्र सूत्रे किं करोति? ऋ इत्येव वदति। ऋ इति वक्तव्य इति वचनेन किम् अभिप्रेतं तस्य इति चेत् ऋवर्णस्य ये सवर्णाः सन्ति ऋकारलृकाराः ते सर्वे अपि तत्र ऋ इति विनापि प्रत्याहारं तत्र ऋलृवर्णयोः ग्रहणं भवति। अतः ऋक् इति वा अथवा लृक् इति वा प्रत्याहारं नैव शास्ति। तर्हि किं किम् आयातम्? अक् इति प्रत्याहारः, इक् इति प्रत्याहारः, उक् इति च प्रत्याहारः। एवं त्रयाणां प्रत्याहाराणां सङ्ग्रहः यथा स्यात् अथवा निष्पत्तिर्यथा स्यात् इत्येवमर्थम् अत्र ऋलृक् इति सूत्रे ककारम् इतं करोति, अनुबन्धं करोति। एवं च अस्य सूत्रस्य अर्थः ऋलृवर्णौ ऋलृ इत्येतौ वर्णौ उपदिश्य पूर्वांश्च अन्ते ककारम् इतं करोति,
प्रत्याहारार्थम् इति आगतम्। अवगतं वा? इदानीं प्रश्नः आयाति किमिति इति चेत् एते अकारादयः वर्णाः ये उपदिश्यन्ते तेषां प्रयोगविषयाः अधिकाः सन्ति। तेषाम् अ इत्यस्य वर्णस्य प्रयोगः बहुत्र भवति। इकारस्यापि तथैव भवति, उकारस्यापि तथा भवति, ऋकारस्यापि तथा अस्ति। परन्तु लृकारस्य भूयान् प्रयोगविषयः नास्ति। लृ इति वर्णस्य प्रयोगः कुत्र कुत्र भवति इति चेत् कृपु सामर्थ्ये इति धातुर्वर्तते। तस्य कृपु सामर्थ्ये इति धातोः ऋकारस्य स्थाने लृकारादेशः अथवा ऋवर्णस्य यो या रेफश्रुतिर्भवति तस्याः श्रुतेः लत्वादेशः भवति, लकारादेशः अथवा लत्वश्रुतेरादेशः भवति कृपोरोलः इति सूत्रेण। अन्येषां वर्णानाम् उपदेशेन बहुत्र प्रयोजनं भवति, अतः तेषाम् उपदेशनं साधु। परन्तु अयं लृवर्णः यः वर्तते, लृक् इति सूत्रे द्वितीयः वर्णः लृ इति, तस्य लृवर्णस्य प्रयोगः अधिकः नास्ति। तस्य अभावात् अधिकप्रयोगाभावात् यत्र उपदेशते, यत्र इष्टं भवति तत्रैव उपदेशनं कुर्वन्तु। अत्र यत्र बहूनां उपयोगाय भवति तेषां वर्णानाम् उपदेशमध्ये अस्य लृवर्णस्य उपदेशनं व्यर्थं, तस्य प्रयोजनं नास्ति इत्याशङ्क्य इदानीम् उपन्यस्यति। किमिति? अकारादयो वर्णाः प्रचुरप्रयोगविषयाः। प्रचुराः इत्युक्ते भूयान्, अधिका इति। अकारादयो वर्णाः प्रचुरप्रयोगविषयाः, तेषां सुज्ञानम् उपदेशे प्रयोजनं, तेषां सम्यज्ञानं सुज्ञानम् उपदेशे प्रयोजनं भवति, प्रयोजनाय तिष्ठति। अकारादीनां वर्णानाम् उपदेशनं यदस्ति, अयुवुन् इत्यत्र अ इ उ ऋ इति एतेषां वर्णानां तावत् अकारादयः इत्युक्ते ऋकारपर्यन्तम्, अ इत्यारभ्य ऋकारपर्यन्तम् अ इ उ ऋ इति चतुर्णां वर्णानां प्रचुरप्रयोगविषयत्वात् तेषां सुज्ञानार्थम् उपदेशः प्रयोजनाय भवति। परन्तु लृकारस्तु क्लृप्स्थः एव प्रयुज्यते। कृपु धातु, कृपु सामर्थ्ये इति धातुर्वर्तते, तस्यैव क्लृप् इति रूपान्तरं भवति प्रयोगे। कृ इति अस्ति, तस्य क्लृ इति भवति। तस्य एकस्यैव धातोः लृवर्णस्य एकधातुविषयत्वात् किमर्थम् अत्र उपदेशः क्रियते इति प्रष्टुराशयः। अकारादयो वर्णाः बहुत्र दृश्यन्ते, परन्तु लृवर्णस्य कृपु सामर्थ्ये इति एकधातुविषयकः, अतः किमर्थम् अत्र उपदेशः? कृपोरोलः, अत्र इदं सूत्रं वर्तते अष्टाध्यायी मध्ये, अष्टमाध्यायस्य द्वितीये पादे इदं सूत्रं वर्तते कृपोरोलः इति। कृप इति धातोः रेफश्रुतिर्यत्र वर्तते तस्य रेफश्रुतेः लत्वश्रुतिर्भवति इति सूत्रस्य अर्थः। इति सूत्रात् अस्य धातोः रेफस्य लत्वं विधीयते। लत्वे कृते किं भवति? कृ इति यदस्ति तत् क्लृ इति भवति। कृ इति धातुः ऋवर्णयुक्तः वर्तते, सः क्लृ इति भवति। इदानीं क्लृ इति स्थिते तस्य अच्त्वं स्यात् खलु? अच्त्वम् आश्रित्य कृ इति अवस्थायां ऋकारस्य अच्त्वात् अच्कार्याणि भवन्ति। एवं लृवर्णस्यापि अच्कार्यं यथा स्यात् इत्येवमर्थम् अत्र उपदेशेन, लृक् इति सूत्रे लृवर्णस्य उपदेशेन तस्यापि अच्त्वं भवति। अच्त्वे सति अच्कार्याणि भवन्ति इति इत्येवमर्थम् अत्र लृवर्णस्य उपदेशः कृतः इति कश्चित् वदेत। लृक् इति प्रत्याहारे लृवर्णस्य उपदेशेन किं प्रयोजनम् इति चेत् लृ इति वर्णस्यापि अच् इति संज्ञा यथा स्यात्, अक् इति संज्ञा यथा स्यात् इत्येवं खलु वक्तव्यम्। इदानीं लृवर्णस्य अच्त्वम् आश्रित्य यत् कार्यमस्ति तत् कुत्र अस्ति? अजाश्रयाणि कार्याणि कुत्र सन्ति इति चेत् पूर्वत्र सिद्धात् सिद्धकाण्डे वर्तन्ते। तानि कार्याणि सर्वाण्यपि सिद्धकाण्डे वर्तन्ते।
तेषां सिद्धकाण्डे स्थितत्वात् तेषाम् अच्कार्याणां पूर्वत्रासिद्धम् इत्यसिद्धत्वेन किं भवति? ऋवर्णस्य स्थाने योऽयं लृवर्णादेशः कृतः सः असिद्धो भूत्वा किं भवति? पुनः ऋ इत्यनेन आकारेण दृश्यते। तेन ऋकारमाश्रित्येव अच्कार्याणि सिद्ध्यन्ति। लृवर्णस्य आदेशेऽपि लृवर्णादेशे सत्यपि तस्य अच्त्वा भावेऽपि कोऽपि दोषः नास्ति इति पृष्ठुराशयः अग्रे भवति। पश्यन्तु किं वदति सूत्रकारः अथवा वृत्तिकारः। क्लृपेश्च पूर्वत्रासिद्धम् इति लत्वम् असिद्धं तस्य असिद्धत्वात् ऋकार एव अच्कार्याणि भविष्यन्ति इति। किमर्थं? लृकार उपदिश्यते। इदानीं कृपुसामर्थ्ये इति धातोः रेफस्य ऋवर्णस्य स्थाने लृवर्णादेशः क्रियते चेत् तत् कुत्र क्रियते? केन सूत्रेण क्रियते इति चेत् कृपोरोलः इति सूत्रात् क्रियते। कृपोरोलः इति सूत्रं कुत्र अस्ति इति चेत् पूर्वत्रासिद्धे अस्ति, असिद्धे काण्डे वर्तते। असिद्धकाण्डोक्तत्वात् तस्य लत्वस्य तस्य असिद्धत्वात् तस्य असिद्धत्वात् किं भवति? असिद्धे सति किं भवति? लृ इति यदासीत् तत् इदानीं यदस्ति आदेशभूतः लृवर्णः असिद्धो भूत्वा किं भवति? ऋवर्णेन परिवर्त्यते अथवा पुनः तस्य ऋवर्णस्य एव प्रत्यापत्तिर्भवति। ऋवर्णप्रत्यापत्तौ सति किं भवति? ऋकारमाश्रित्येव ऋकारे एव अच्कार्याणि भविष्यन्ति इति किमर्थम् उपदेशः? एतत् सर्वम् उदाहरणमाध्यमेन पश्यामः, उदाहरणेन स्पष्टीभवति। अवगतं वा? कृपोरोलः इति सूत्रं च पूर्वत्रासिद्धम् इति असिद्धकाण्डे पठितं। यदि किञ्चित् अच्कार्यमस्ति तदस्ति कुत्र? सिद्धे काण्डे। सिद्धे काण्डे लत्वस्य सिद्धत्वात् ऋकारे एव अच्कार्याणि भविष्यन्ति इति। किमर्थम् अत्र लृवर्णस्य उपदेशं कुर्वन्ति भवन्तः इति पृष्ठुराशयः। ऐवुण् ऋलृक् इति सूत्रे ऋकारस्य उपदेशेन ऋकारस्य अच्त्वादि संज्ञां कुर्वन्तु भवतु, परन्तु लृवर्णस्य पुनः पाठः नैव करणीयः इति पृष्ठुराशयः। लृवर्णस्य तावत् ग्रहणं ऋकारेणैव भवति। कुतः इति चेत् ऋलृवर्णयोः मितः सावर्ण्यं वाच्यम् इति उक्तत्वात् ऋकारे उपदेशे ऋकारस्य उपदेशे कृते ऋकारेण तस्य सवर्णीभूताः अन्येपि वर्णाः लृवर्णादयः अपि तेनैव सङ्गृह्यते अथवा सङ्गृह्यन्ते। अतः पुनः उपदेशनं नैव अपेक्षितम् इति। तुल्यन्यायेन नाम यथा अकारः उपदिश्यते ऐवुण् सूत्रे, तस्य दीर्घाः प्लुताः अथवा तेषां भेदाः ते अपि उपदिश्यन्ते वा? अ इति सूत्रं वर्तते। ऐवुण् सूत्रे अ इति अकारः एकः केवलः उपदिश्यते। तस्य दीर्घाणां प्रभेदानां नाम अ इति अथवा प्लुतस्य आ इत्यस्य सानुनासिकस्य निरनुनासिकस्य उदात्तस्य स्वरितस्य अनुदात्तस्य ये अकाराः सन्ति तस्यैव भेदाः, तेषामपि उपदेशनं करोति वा सूत्रकारः? नैव करोति। अ आ आ आ आ इत्येवं वदति वा? किमपि न करोति। केवलम् अ इति एकस्यैव वर्णस्य उपदेशनं कृत्वा तेषां सर्वेषां प्रभेदानां सावर्ण्यग्रहणेन ग्रहणं यथा स्यात्, अणुदित् सवर्णस्य च प्रत्ययः इति सूत्रेण तेषां सर्वेषां सवर्णानां ग्रहणं यथा स्यात् इति सावर्ण्येन तेषां ग्रहणं कारयति। सवर्णग्राहकेन सूत्रेण तेषां सर्वेषां सवर्णानां ग्रहणं कारयति। एवमेव ऋवर्णस्य उपदेशेनैव तस्य सवर्णस्यापि लृवर्णस्य ग्रहणं भवति। पुनः लृ इति पुनः पाठः नैव अपेक्षितः। यदि चेदपेक्षितः सोऽपि लृकारः कृपुसामर्थ्ये इति धातोः कृपोरोलः इति सूत्रात् ऋवर्णस्य स्थाने लृवर्णादेशः यदा भवति तत्रैव श्रूयते लृकारः लृवर्णः। तत्रैकस्य धातोः विषये तत्रैव विशदीकृत्वा तत्र यदपेक्षितम् अत्र लृवर्णः इति कश्चित् वर्णः वर्तते, सोऽपि अच्त्वेन ज्ञेयः, एवं कृत्वा तत्र व्याख्यानेन सर्वम् इष्टं साधयितुं शक्यते। पुनः किमर्थम् उपदेशनं कुर्वन्ति इति सर्वम् आश्रित्य प्रश्नं कुर्वन्ति अत्र। अवगतं वा? इदानीं लृकारे अच्कार्याणि कानि, अजाश्रयाणि कार्याणि पश्यामः।
लृ इति वर्णस्य अच्त्वम् अपेक्षितं खलु, यदर्थम् अत्र उपदेशः क्रियते। लृक् इति सूत्रे लृकारस्य उपदेशः किमर्थं क्रियते? लृ इति वर्णस्य अच् इति संज्ञा यथा स्यात्, अक् इति संज्ञा यथा स्यात् इत्येवमर्थम् अत्र लृक् इति सूत्रे लृकारस्य पाठः क्रियते खलु। इदानीं कृपु सामर्थ्य इति धातुः कुत्र पठितः? धातुपाठे पठितः। अयं धातुः कीदृशः अस्ति इति चेत् अन्तोदात्तः वर्तते। अन्तोदात्तः वर्तते। कः? अयं कृपु सामर्थ्य इति धातुः। अयं कृपु सामर्थ्य इति धातोः ऋकारः कृपु सामर्थ्य इति धातुः कृ इत्यत्र ऋकारः, पु इत्यत्र ऊकारश्च। ऊकारः सानुनासिकः इति कृत्वा ऊकारस्य उपदेशे अच अनुनासिक इति सूत्रेण लोपः इत्संज्ञा भवति, इत्संज्ञापूर्वकं तस्य लोपः भवति, कृप् इति भवति धातुः। इदानीं कृप् इति धातोः योऽयं ऋकारः वर्तते स आद्यन्तवद्भावेन स एव आदिः स एव अन्तश्च। कृप् धातोः ऋकारः ककारोत्तरः ऋकारः सः आद्यन्तवद्भावेन स एव आदिः स एव च अन्तः। एवं च ऋकारः एव अन्तः अन्तिमः इति कृत्वा तस्यैव धातोः इति सूत्रेण अन्तोदात्तत्वं भवति। धातुमध्ये यो अयम् अन्तिमः स्वरः भवति अच्, तस्य उदात्तः इति संज्ञा भवति। तस्य स्थाने योऽयम् आदेशो भवति लृ, सोऽपि उदात्तः इष्टः। क्लृप् इति भवति यदा कृ प इति स्थिते कृ इत्यस्य ऋकारस्य लृवर्णे आदेशे कृते क्लृप् इति धातुर्भवति। तस्य क्लृप् इति धातोः ऋकारस्यापि किमिष्टम्? उदात्तसंज्ञा इष्टा। तस्य उदात्तः क्लृप् इति धातोः ऋकारस्यापि उदात्तत्वम् इष्टमस्ति। उदात्तत्वं कस्य धर्मः? अज् धर्मः खलु। उच्चैरुदात्तः नीचैरनुदात्तः समाहारस्वरितः इति उदात्तः अनुदात्तः स्वरितः इति धर्माणां तत्र संज्ञा कृता। केषां ताः संज्ञाः इति चेत् अचाम्, अचश्च इति परिभाषा वर्तते। अष्टाध्यायी भवति वा भवतां सर्वेषां पार्श्वे? इदानीमस्ति वा? इति चेदस्ति तर्हि प्रथमाध्यायस्य द्वितीये पादे एतानि सूत्राणि सन्ति, तं पश्यन्तु कृपया। प्रथमाध्यायस्य द्वितीये पादे अचश्च उच्चैरुदात्तः नीचैरनुदात्तः समाहारस्वरितः इति एतेषां सूत्राणां पाठः वर्तते। एकवारं पश्यन्तु। तत्र अचः इति परिभाषा, अचः इति सूत्रस्य अचः इति पदम् अनुवर्तते। दृष्टं वा? हाँ, अष्टाध्यायी मध्ये अस्ति, एकवारं पश्यन्तु। हाँ, केवलम् हाँ, अचश्च इति सूत्रस्य अनन्तरमेव एतानि सूत्राणि पठितानि। अचश्च, तदनन्तरम् उच्चैः उदात्तः नीचैः अनुदात्तः समाहारस्वरितः। एतत् सूत्रत्रयमपि अग्रेपि सन्ति सूत्राणि, परन्तु अचः इति सूत्रस्य अचः इति पदम्, अचश्च इति सूत्रस्य अचः इति पदम् एतेषु सूत्रेषु अनुवर्तते। अचः उदात्तसंज्ञा भवति, अचः एव अनुदात्तसंज्ञा भवति, अचः एव स्वरितसंज्ञा च भवति। एवं च उदात्त अनुदात्तस्वरिताः इति एताः संज्ञाः केषामस्ति इति चेत् अज्वर्णानां सन्ति। इदानीं कृपधातोः योऽयं ऋकारः वर्तते तस्य स्थाने विधीयमानः लृकारश्च उदात्तगुणयुक्तः अथवा उदात्तगुणधर्मः युक्तः यदि भवेत् तर्हि सः लृकारोपि अच्छन्यको भवेत् खलु। तस्य अच्त्वाभावे उदात्तसंज्ञा न स्यात्। तस्य उदात्तः इति अस्य गुणस्य तस्मिन् आरोपः नैव स्यात्। अतः तत्सिद्धये किं कृतं? ऋकारस्यापि अत्र पाठः कृतः। अवगतं वा? पश्यामः। इदानीं
कल्पते इति एकम् उदाहरणं। कल्पते इति एकम् उदाहरणं। कृपुसामर्थ्ये इति धातुः। कृपुसामर्थ्ये इति धातुर्वर्तते। कृपुसामर्थ्ये इति धातोः कल्पते इति कस्य लकारस्य इदं रूपं? कस्य लकारस्य, कस्य पुरुषस्य, कस्य वचनस्य इदं रूपं? सामर्थ्ये कल्पते। कल्पते आत्मनेपदमस्ति। आत्मनेपदं सत्यं। आत्मनेपदं प्रथमपुरुषे एकवचनं। लकारः लकारः लट् लकार। लट् लकारः। वर्तमानकाले लट् लकारः, प्रथमपुरुषः एकवचनम्, आत्मनेपदं च। अस्तु वा? इदानीं कृपुसामर्थ्ये इति धातोः तस्य लट् लकारस्य स्थाने तत् सर्वं कृतं, ते इति आगतं। प्रथमपुरुष एकवचनं त इति, तस्य स्थाने तस्य टित् भागे एकारादेशः ते इति। कृप् मध्ये शप् इति प्रत्ययः। प्रक्रियां जानन्ति वा भवन्तः? एतत् पूर्वं कृप् शप् ते इति एतावत् पर्यन्तं प्रक्रियां जानन्ति वा सर्वे? आम् आम् जानन्ति वा? आम् महोदय। अस्तु, तर्हि कृप् शप् ते शप् प्रत्ययः केन सूत्रेण भवति? कर्तरि शप्। कर्तरि शप् भवतु। ते इति प्रत्ययः आत्मनेपदानां टेरे। टितात्मनेपदानां टेरे इति सूत्रेण एत्वं त इति प्रत्ययः तस्तस्थमिपां न किं सिप्तस्थ इति सूत्रेण तत्र अष्टादशानां प्रत्ययानाम् अष्टादशानाम् आदेशः भवति। तेषु तङानाम् आत्मनेपदम् इति आत्मनेपदसंज्ञकानाम् एकवचनं प्रथमपुरुषस्य एकवचनस्य त इति, तस्य त इत्यस्य एकाराः टितात्मनेपदानां टेरे। एतत् सर्वं भवन्तः जानन्ति एव। अत्र अवधेयं किम् इति चेत् अत्र स्वरस्य विषये कश्चन विषयः वर्तते, कश्चित् विषयः वर्तते। किं किं जातम् अत्र एतद् मनसि निधेयं। किमिति इति चेत् यथा वयं शब्दं साधयामः, शब्दप्रक्रियां कुर्मः, तत्र शब्दप्रक्रिया यदा भवति तत्र यथा यथा प्रत्ययस्य समावेशः भवति अथवा आदेशानां च समावेशः भवति तथा तथा स्वरस्यापि समावेशः भवति। स्वरस्य प्रत्ययादेशस्य समानकाले एव स्वरस्यापि समावेशः भवति। कथम् इति पश्यामः। कृप् इति धातुर्वर्तते। कृप् इति धातोः अनन्तरं किं जातं? किं शप् प्रत्ययः आदौ प्रविष्टः वा अथवा ते इति प्रत्ययः आदौ प्रविष्टः वा? कः क्रमः? ते इति प्रत्ययः आदौ भवति। तदनन्तरं कर्तरि सार्वधातुके परतः शप् इति प्रत्ययः भवति इति कृत्वा अनन्तरं शप् इति आयाति। एवं क्रमः। सो आदौ कः प्रत्ययः आगतः? ते। अयं ते इति प्रत्ययस्य कः स्वरः? अष्टाध्यायी अस्ति खलु सर्वेषां पार्श्वे? पश्यन्तु, तृतीयाध्यायस्य सत्यं, तृतीयाध्यायस्य प्रथमे पादे इदं तृतीयं सूत्रं। प्रत्ययः परश्च आद्युदात्तश्च। तृतीयाध्यायस्य प्रथमे पादे तृतीयं सूत्रम् आद्युदात्तश्च। योऽयं प्रत्ययः भवति सः आद्युदात्तो भवति। प्रत्ययस्य आदिमः अच्ययः भवति, सः उदात्तगुणयुक्तो भवति इत्यर्थः। सो यदा उदात्तगुणयुक्तः भवति तस्य समानन्तरं किं भवति? एकः नियमः स्वरविषये कः इति चेत् सतिशिष्टः स्वरः बलीयान् इति एकः नियमः वर्तते। सतिशिष्टस्वरो बलीयान् इति एकः नियमः। कः तस्य नियमस्य अर्थः इति चेत् सति, यस्मिन् सति, यस्मिन् जाते यः शिष्टौ भवति सः स्वरः बलीयान् भवति। इत्युक्ते पूर्वम् एक धातुः आसीत्, कृपु इति धातुः आसीत् खलु, तस्यापि कश्चन स्वरः आसीत्। कः असौ स्वरः? कृपु इत्यत्र ऋकारे उदात्तः।
अयं ऋकारः उदात्तगुणयुक्तः आसीत्। एवं च कृ इति उदात्तः आसीत्। कृप् इति धातोः ऋकारः उदात्तः आसीत्। तदनन्तरं ते इति प्रत्यये जाते कः अनन्तरः जातः इदानीम्? आद्युदात्तश्च इति ते इत्यत्र उदात्तः। सोऽयम् उदात्तः अयम् अनन्तरः जातः, सः पूर्वम् उदात्तं बाधते। एकस्मिन् शब्दे एक एव उदात्तः तिष्ठति। अयं नियमः। एकस्य शब्दस्य एक एव उदात्तः भवति। बहवः उदात्ताः नैव शक्यन्ते एकस्मिन् शब्दे। अयं नियमः। एकस्य शब्दस्य कुत्र उदात्तः भवति इति द्रष्टव्यम्। आदि उदात्तो वा, अन्त उदात्तो वा, मध्योदात्तो वा इति एवं क्रमेण शब्दानां परिचयः स्वरज्ञाः कुर्वन्ति। स्वरविदः ये जनाः सन्ति, विद्वज्जनाः, ते कथम् अभिधास्यन्ति शब्दान् इति चेत् अयम् आद्युदात्तः शब्दो वा, मध्योदात्तः शब्दो वा, अन्तोदात्तः शब्दो वा इत्येवं रूपेण व्यवहरन्ति। तस्य व्यवहारस्य को अभिप्रायः इति चेत् एकस्य शब्दस्य मध्ये एक एव स्वरः उदात्तयुक्तः भवति। इदानीं कृप इति धातुः उदात्तगुणयुक्तः आसीत्। तस्य धातोः अनन्तरं, तस्मात् धातोरनन्तरं यदा ते इति प्रत्ययः विहितः, इदानीम् उदात्तः ते इत्यस्य एकारे वर्तते इति कृत्वा कृप इति धातोयोऽयम् उदात्तः आसीत्, स गतः, स निर्गच्छति। कृप इति धातोः ऋकारे यः उदात्तः आसीत् अथवा ऋकारः उदात्तगुणयुक्तः आसीत्, स इदानीं निर्गच्छति। तस्मात् ते इत्यत्र स्वरः भवति। किमर्थं ते इत्यत्र न अपगतः? कुतः इति चेत् ते अयं नियमः कः इति चेत् सतिशिष्टस्वरो बलीयान्, अनन्तरः विधीयमानः स्वरः बलीयान् भवति, पूर्वं स्वरं बाधते इत्यर्थः। अनन्तरम् अनन्तरं ये स्वराः आगच्छन्ति, प्रत्ययस्य समावेशेन वा, आदेशस्य समावेशेन वा, अथवा सूत्रस्य प्रभावेन वा, सूत्राण्यपि आदेशं कुर्वन्ति। अत्र स्वरः भवतु, अत्र स्वरः अपगच्छतु इत्येवं कृत्वा सूत्रेषु अपि सूत्रादपि स्वरस्य विधानं भवति। ते अपि तत्र प्रधानाः भवन्ति, तत्र बलीयांसः भवन्ति ते स्वराः। इदानीं ते इत्यत्र स्वरः आगतः, तत्र उदात्तः स्वरः आगतः इति कृत्वा कृ इति धातोः मध्ये योऽयम् उदात्तः आसीत्, स निर्गच्छति। तस्मात् कृप धातोः ऋकारः इदानीम् उदात्तगुणयुक्तः नास्ति। तर्हि तस्मिन् किं भवति इति चेत् अनुदात्तं पदमेकवर्जम् इति सूत्रं वर्तते। अनुदात्तं पदमेकवर्जम् इति सूत्रं वर्तते। कुत्र अस्ति इदं सूत्रं? षष्ठाध्यायस्य प्रथमे पादे वर्तते। 50 संख्या, सूत्रसंख्या 150। अनुदात्तं पदमेकं वर्जम्। In one pada there can be only one ek pada mein ek hi anudatta hoता है। one udatta, the rest will turn into anudatta. अच्छा, एकं वर्जम् अनुदात्तं भवति। एकं वर्जम् अनुदात्तं भवति। एकं किम्? एकम् इत्युक्ते तत्र उदात्तम् अथवा स्वरितम्। उदात्तं स्वरितं वा एकं वर्जं सर्वम् अनुदात्तं भवति इति नियमः। इदानीं ते इत्यत्र यदा उदात्तः आगतः, तस्मिन् उदात्ते आगते सति अन्यत् सर्वं किं भवति? अनुदात्तं भवति। इदानीं कृप् इति धातुः अनुदात्तः जातः। तदनन्तरम् अस्माभिः किं कृतं? शप् इति प्रत्ययम् आनीतम्। अस्माभिः शप् इति प्रत्ययः आनीतः। अयं च शप् प्रत्ययः कीदृशः अस्ति इति चेत् पकार इत् अस्ति, अस्य पित् प्रत्ययः खलु। पित् प्रत्ययः शप् इति प्रत्ययस्य अकारः अवशिष्यते, शकारः अपि लुप्यते, पकारोऽपि लुप्यते। अयं पित् प्रत्ययः यद्भवति सः अनुदात्तः भवति। केन सूत्रेण? अनुदात्तौ सुप्पितौ। तृतीयाध्यायस्य प्रथमपादे चतुर्थं सूत्रं। प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ।
तृतीयाध्यायस्य प्रथमे पादे चतुर्थं सूत्रं पश्यन्तु। यदि अष्टाध्यायी अस्ति चेत् तत्र पश्यन्तु। अस्ति वा? अनुदात्तौ सुप्पितौ सुप् प्रत्ययाः। सुप् इत्युक्ते सु ओजस् अम्मोक्षस् इति सर्वे विभक्ति प्रत्ययाः। तदनन्तरं पित् प्रत्ययाः, पकार इत् येषां प्रत्ययानां सन्ति ते सर्वे अपि पित् प्रत्ययाः। ते उभे अपि किं भवतः? अनुदात्तौ भवतः। सुप्पितौ अनुदात्तौ भवतः। एवं च शप् इति प्रत्ययः इदानीं कीदृशः इति चेत् अनुदात्तः अस्ति। अतः अनुदात्तः एव आगतः इति कृत्वा ते इत्यत्र योऽयम् उदात्तः अस्ति सः तथैव तिष्ठति। कृप् शप् ते इति अस्ति। अवगतं वा एतावत्पर्यन्तम्? अस्य अनन्तरं किं भवति? गुणो भवति पुगन्तलघूपधस्य च इति सूत्रेण। पुगन्तलघूपधस्य च इति सूत्रेण शप्रत्ययः सार्वधातुकः इति कृत्वा तस्मिन् परतः ऋकारस्य गुणः भवति। उपधाभूतस्य ऋकारस्य इग्वर्णस्य किं भवति? गुणो भवति। गुणः भवति चेत् किं भवति? कृप् इति यदस्ति ऋवर्णस्य स्थाने अण् प्रसज्यमानः रपरः सन् प्रवर्तते इति कृत्वा कर्प् इति भवति। कृप् इति धातुः इदानीं कर्प् इति जातः। कर्प् आ ते इति अस्ति। एवमेव खलु? ओहो, मया कश्चन दोषः तस्मिन् पठितः। भवतु। ते ते इत्यत्र स्वरितः दृश्यते, तत् उदात्तमेव भावयन्तु। स्वरितः नास्ति तसः। स्वरितस्य चिह्नम् ऊर्ध्वरेखा, अनुदात्तस्य अधोरेखा। मया अत्र लेखने कश्चन दोषः, प्रमादः कृतः। तत्र ते इत्यत्र स्वरितगुणं कृतं मया। तत् उदात्तमेव भावयन्तु। भवतु। कृप् इति धातुः इदानीं पुगन्तलघूपधस्य च इति गुणे कृते कर्प् इति जातम्। इदानीं पुगन्तलघूपधस्य च इति सूत्रेण गुणे जाते कर्प् अ ते इति अस्ति। अस्य अनन्तरं कृपोरोलः इति सूत्रम् अत्र सञ्चारितो भवति। कृपोरोलः इति सूत्रं किं वदति? कृप इति धातोः योऽयं रेफः वर्तते तस्य लकारादेशो भवति इति। कृप इति धातोः योऽयं रेफः तस्य लकारादेशो भवति इति सूत्रार्थः। किं भवति? इदानीं र इत्यस्य ल इति आदेशः भवति। इति रेफस्य लत्वे आदेशे कृते, लकारादेशे कृते किं भवति? कल्प अते इति भवति। कल्प अते इति आदेशः भवति। अवगतं वा? इदानीं कल्प महोदय, एकः प्रश्नः अस्ति। अत्र तु ऋकारः अस्ति, रेफः कुत्र अस्ति महोदय? गुणे जाते कर्प् इति भवति। कृप् इति धातुरासीत्, तस्य गुणे जाते अर् आदेशः भवति। ऋवर्णस्य गुणः अर्, तस्य अर् इति रेफस्य लकारादेशे कृते अल् इति भवति। कल्प् इति भवति। इदानीं कल्प् अते इति स्थितिः। अत्र मम प्रमादः, तत् भवन्तः सर्वे समीकृत्य पश्यन्तु। ते ते इति यदस्ति तत्र स्वरितगुणः प्रदर्शितः, स्वरितचिह्नं तत्र वर्तते। तत् उदात्तं भावयन्तु। अत्रैव उदात्तगुणः इदानीमपि अस्ति एतावत्पर्यन्तं। ते ते इति स्वरितं नास्ति, तत्र उदात्तः एव अस्ति। कल्प आते इति स्थितिः। कृपोरोल इति सूत्रस्य सञ्चारस्य अनन्तरं कल्प आते इति अस्ति। इदानीं गुणः उदात्तः कुत्र अस्ति? ते इत्यत्र अस्ति। कल्प इत्यत्र अकारः योऽयं वर्तते, तस्य अकारस्य
इदानीं ऋकारः कः आसीत्? अनुदात्तः आसीत् खलु? कृप् इति यदा स्थितः आसीत् धातुः तदा ऋ इत्यस्य अनुदात्तः आसीत्, ऋकारः अनुदात्तः आसीत्। तस्य स्थाने विधीयमानः अकारादेशः गुणः सोऽपि किं भवति? अनुदात्तः भवति। एवं च कल्प इत्यत्र अकारोऽपि किम् अस्ति? अनुदात्तः एव अस्ति। अस्ति वा? कल्प इत्यत्र अकारोऽपि अनुदात्तः अस्ति। तस्य अनन्तरं इदानीं ते इत्यत्र योऽयम् एकारः वर्तते तस्य अनुदात्तादेशो भवति। अयं ते इति उदात्तः आसीत्, इदानीं सः अनुदात्तेन परिवर्त्यते। केन सूत्रेण? तास्यनुदात्ते ङितुपदेशा लसारो धातुकम् अनुदात्तम् अह्निविङ्गोः इति सूत्रं वर्तते। तास्यनुदात्तेत् ङितुपदेशात् लसार्वधातुकम् अनुदात्तम् अह्निविङ्गोः इति सूत्रं वर्तते। कुत्र अस्ति? षष्ठाध्यायस्य प्रथमे पादे वर्तते, अन्ते प्रायेण। तस्य सूत्रस्य को अर्थः इति चेत् लसार्वधातुकं, लकारस्य स्थाने योऽयं सार्वधातुकम्, लकारादेशभूतः योऽयं सार्वधातुकः, तस्य अनुदात्तं भवति। लसार्वधातुकम् अनुदात्तं, लकारस्य स्थाने योऽयम् आदेशः सः अनुदात्तगुणयुक्तो भवति, उदात्तः नैव तिष्ठते। इदानीं ते इत्यत्र योऽयम् एकारः उदात्तः आसीत् स इदानीम् अनुदात्तः जातः। तर्हि अस्मिन् शब्दे सर्वे अनुदात्ताः जाताः? एवं तु न स्यात्। एकस्वरस्तावत् उदात्तः तिष्ठेत। तर्हि इदानीं कः तिष्ठति उदात्तगुणयुक्तः इति चेत् तत्र धातोः इति सूत्रं वर्तते। तस्मिन्नेव षष्ठे अध्याये प्रथमे पादे इदं सूत्रं धातोः इति सूत्रं वर्तते। धातोः सूत्रेण किं भवति? धातोः अन्तः उदात्तो भवति। धातोः योऽयम् अन्तिमो वर्णः भवति स उदात्तगुणयुक्तो भवति इति सूत्रार्थः। अत्र धातुभागः कः? कल्प इति। तस्य अन्तिमः वर्णः कः? अन्तिमः अच् कः? ककारोत्तरः अकारः। स इदानीं किं भवति? उदात्तगुणयुक्तो भवति। ते इत्यस्मात् उदात्तः अपक्रम्य ककारोत्तरे अकारे समाविशति उदात्तः। इदानीं कल्पते इत्यत्र ककारः उदात्तः जातः। ते इति अनुदात्ते जाते तास्यनुदात्ते ङितुपदेशा लसार्वधातुकम् अनुदात्तम् इति सूत्रेण ते इति अनुदात्ते जाते धातोः इति सूत्रेण ककारोत्तरः अकारः उदात्तः जायते। तस्मिन् जाते किं किं भवति? अनुदात्तं पदम् एकवर्जम् इति कृत्वा सर्वम् अनुदात्तमेव भवति। ककारः एकः उदात्तः तिष्ठति, अन्यद् उभयमपि अनुदात्तमेव। क इति अकारः उदात्तः, शप् इत्यत्र अकारः अनुदात्तः, ते इत्यपि एकारः सोऽपि अनुदात्तः। एतस्य अनन्तरम् उदात्तादनुदात्तस्य स्वरितः इति सूत्रं वर्तते। उदात्तस्य अनन्तरं योऽयम् अनुदात्तः भवति सः स्वरितरूपेण परिवर्त्यते। तस्य स्वरितादेशो भवति। उदात्तात् अनुदात्तस्य स्वरितः। अस्य सूत्रस्य व्याख्यानं नापेक्षितम् इति मन्ये। उदात्तात् पञ्चमी विभक्तिः को अर्थः? उदात्तात् इत्यत्र पञ्चमी विभक्तिर्वर्तते। को अर्थः तस्य पञ्चमी विभक्तेः? उदात्तादनन्तरस्य, उदात्तादुत्तरस्य, अनन्तरस्य अथवा उत्तरस्य, उदात्तात् अनुदात्तस्य, अनुदात्तस्य स्थाने किं भवति? स्वरितः भवति। उदात्तात् अनुदात्तस्य स्वरितः। उदात्तस्य अनन्तरं योऽयम् अनुदात्तः। कुत्र अस्ति अनुदात्तः? उदात्तस्य अनन्तरः शप् इत्यत्र अकारः अनुदात्तः। सः इदानीं किं भवति? अनुदात्तः स्वरितेन प्रवर्तते, स्वरितः भवति।
कल्प अ इति भवति। ते इति इदानीम् अनुदात्तः एव अस्ति। तस्य अनुदात्तस्य ते इत्यत्र विद्यमानस्य अनुदात्तस्य किं भवति? स्वरितात् संहितायाम् अनुदात्तानाम् इति सूत्रं वर्तते। स्वरितात् संहितायाम् अनुदात्तानाम् इति सूत्रं वर्तते। कुत्र अस्ति? प्रथमाध्यायस्य द्वितीये पादे वर्तते। अष्टाध्यायीं पश्यन्तु। तत्र एकश्रुतिदूरात् सम्बुद्धौ इति सूत्रात् एकश्रुतिः इति अनुवर्तते। अष्टाध्यायीं कृपया पश्यन्तु सर्वे। प्रथमाध्यायस्य द्वितीये पादे आदौ एकोनचत्वारिंशत्तमं सूत्रं लब्धं वा? तत्र एकश्रुतिदूरात् सम्बुद्धौ यज्ञकर्मण्यजपन्यूङ्खसामसु उच्चैस्तरां वापषट्कारः विभाषा छन्दसि न सुब्रह्मण्यायां स्वरितस्य तूदात्तः देवब्रह्मणोरुनुदात्तः स्वरितात् संहितायाम् अनुदात्तानाम् इति सूत्रम् लब्धं वा? अयं क्रमः अनेन क्रमेण सूत्राणि लब्धानि वा? तत्र एकश्रुतिः इति सूत्र इति पदम् अनुवर्तते। स्वरितात् संहितायाम् अनुदात्तानां सूत्रार्थं वर्णयन्तु। स्वरितात् इत्यस्य शब्दस्य को अर्थः? स्वरित के बाद, स्वरितादनन्तरस्य। अनुदात्तानां स्वरितादनन्तरस्य संहितायां विषये, संहितायाम् इत्युक्ते संहितायां विषये, अनुदात्तानाम्, अनुदात्तानाम् इत्यस्य अनुदात्तानां स्थाने, अनुदात्तानां स्थाने किं भवति? उपरिष्टात् एकश्रुतिः इति अनुवर्तते। एकश्रुतिर्भवति, आदेशः भवति। स्वरितादनन्तरस्य विद्यमानानां सर्वेषामपि अनुदात्तानां किं भवति? एकश्रुतिर्भवति। अवगतं वा? इदानीं स्वरितः कुत्र अस्ति? कल्पते इत्यत्र शप् इत्यत्र अकारे वर्तते स्वरितः। शप् इति अयोऽयम् अकारः, सः इदानीं स्वरितः। तस्माद् अनन्तरं किमस्ति? स्वरितादनन्तरं किमस्ति? ते इत्यत्र अनुदात्तः। ते इत्यत्र अनुदात्तः। स अनुदात्तः इदानीं किं भवति? स्वरितादुत्तरस्य अनुदात्तस्य एकश्रुतिर्भवति। यदि एकश्चेत् एकस्य, अनेके सन्ति तर्हि तेषां सर्वेषाम्, अनेकानामपि, अनेकेषामपि भवति। किं भवति? अनेकेषामपि एकाराणाम् एकश्रुतिर्भवति। यदि एकश्चेत् एकस्य, अनेके चेत् तर्हि सर्वेषां, तेषां सर्वेषामपि अनुदात्तानाम् एकश्रुतिर्भवति। इदानीं ते इति किं जातम्? एकश्रुतिः जातः तस्य, ते इत्यस्य एकारस्य। इदानीं कल्पते इत्यत्र उदात्तः कुत्र अस्ति? पृच्छतां पृच्छताम्। क्षम्यताम्, एकश्रुतिः इत्युक्ते? एकश्रुतिः इत्युक्ते अस्मिन् उदात्तः अपि नास्ति, अनुदात्तोऽपि नास्ति, स्वरितोऽपि नास्ति इत्यर्थः। समानः श्रुतिः तस्य। एकश्रुतिः इत्यस्य समाहारः अपि नास्ति। समाहारः किं भवति? स्वरितः भवति। उदात्तानुदात्तयोर् समाहारः सः स्वरितः भवति। उदात्त अनुदात्त स्वरित आहित्यं यदस्ति सा एकश्रुतिः। तस्मिन् उदात्तगुणोऽपि न भवति, अनुदात्तगुणोऽपि न भवति। एवम् उभयोः समाहारः यः स्वरितः सोऽपि न भवति। सा एकश्रुतिः इत्युच्यते। इदानीं कल्पते इत्यत्र कुत्र उदात्तः? अन्ते किं जातं? कल्पते इत्यत्र ककारे ककारोत्तराकारः सः उदात्तः, पकारोत्तराकारः सः स्वरितः, ते इत्यत्र अकारः सः एकश्रुतिः, तस्य एकश्रुतिः। सो इदानीम् अस्य शब्दस्य कथं वर्णनं कुर्वन्ति स्वरज्ञाः इति चेत् आद्युदात्तः शब्दः कल्पते इति आद्युदात्तः शब्दः, आदिमो वर्णः उदात्तगुणयुक्तः। मध्यस्वरितः अथवा अन्तेकश्रुतिः
इत्येवमपि वक्तुं शक्यते, परन्तु स्वरज्ञाः कथं व्यवहरन्ति इति चेत्, शिष्टः व्यवहारः कथं, शिष्टानां व्यवहारः कथम् इति चेत् उदात्तं गृहीत्वा व्यवहरन्ति। उदात्तः कुत्र अस्ति अस्मिन् शब्दे? अत्र उदात्तः क इत्यत्र अकारे वर्तते। कल्पते, कल्पते इति प्रयोगः। अवगतं वा? एकः प्रश्नः। हा, अनुदात्तं पदमेकं वर्जम् एवं सति कथं अस्मिन् पदे एकः उदात्तः एकः चरितः इति स्तः? एकं तत्र सत्यं, तत्र किम् उच्यते, अनुदात्तं पदमेकवर्जम् इति सूत्रं वर्तते, तत्तु अस्ति। इदानीम् उदात्ताद् अनुदात्तस्य स्वरतः इति सूत्रं कुत्र अस्ति? उदात्ताद् अनुदात्तस्य स्वरतः कुत्र अस्ति? असिद्धकाण्डे अस्ति। तस्य सूत्रस्य असिद्धत्वात् अत्र अनुदात्तमेव पश्यति इदं सूत्रम्। भवतु वा? साधु प्रश्नः। एवं च कृत्वा कल्पते इति प्रयोगः जातः। इदानीं कल्पते इति एतेषां स्वरसञ्चाराणां विषयम् अधिकृत्य एतावत्पर्यन्तं चर्चा कृता। अस्याः चर्चायाः ऋलृक् इति सूत्रे का उपयोगिता? ऋलृक् इति सूत्रे लृकारोपदेशे किं प्रयोजनम् इति कृत्वा अस्माभिः प्रश्नः कृतः। तस्य समर्थनं कल्पते इति उदाहरणं दर्शयन्तः भवन्तः उक्तवानाः सन्ति। तर्हि अस्य का उपयोगिता इति पश्यामः। इदानीं कृपोरोलः इति सूत्रस्य सञ्चारस्य अनन्तरं किं जातं? कर्प् इति यदासीत् तत् कल्प् इति जातम् खलु? कृपोरोलः इति सूत्रस्य सञ्चारस्य अनन्तरं किं जातं? कृपुसामर्थ्ये इति धातुः कर्प् इति आसीत्, सः कल्प् इति जातम्। अस्य कृपोरोलः इति सूत्रस्य सञ्चारः अस्माभिः कदा कृतः? पुगन्तलघूपधस्य च इति गुणस्य अनन्तरं कृतः खलु? एवमेव पुगन्तलघूपधस्य च इति सूत्रस्य अनन्तरं कृप् इति धातुः यदा कर्प् इति जातं, तस्मादनन्तरम् अस्माभिः कल्प् इति परिवर्तितं। कृपोरोलः इति सञ्चारेण रेफस्य लकारादेशः कृतः। अयं कृपोरोलः इति सूत्रस्य सञ्चारः पूर्वमपि कर्तुं शक्यते। कुत्र इति चेत् कृपुसामर्थ्ये इति धातु अवस्थायामेव। धातुः यदा शुद्धः प्रत्यय असमाविष्टः, यदा प्रत्ययाः अस्मात् न सञ्जाताः, तस्यामेव अवस्थायाम् अयं कृपु इति धातोः ऋवर्णस्य स्थाने लृ इति आदेशः शक्यते कर्तुम् कृपोरोलः इति सूत्रस्य सञ्चारार्थं। कुतः इति चेत् कृपोरोलः इति सूत्रस्य सञ्चारस्य विषये कश्चन निमित्तः न उपात्तः। अस्मिन् निमित्ते परतः कृप इति धातोः रेफस्य लकारादेशो भवति इति कश्चन निमित्तस्य उपादानं सूत्रे नास्ति। अतः अनैमित्तिकः ऋवर्णस्य स्थाने लृवर्णादेशः अथवा रेफस्य लकारादेशः। कृपोरोलः इति सूत्रे निमित्तस्य अनुपादानात् अस्मिन् निमित्ते परतः ऋवर्णस्य लृवर्णादेशो भवति इति निमित्तस्य अनुपादानात् किं भवति? अनैमित्तिकः आदेशः सर्वं बाधते। कुतः? अन्तरङ्गत्वात्। अन्तरङ्गः बहिरङ्गः इति कश्चन विवेकः वर्तते शास्त्रे। तद् श्रुतम् अस्ति वा भवद्भिः? अन्तरङ्गः बहिरङ्गः इति। अन्तरङ्गः इत्युक्ते अत्यन्तं तत्र निमित्ताभावात् अत्यन्तं स्वार्थं भवति तस्य। उदाहरणार्थं यदि वयं प्रभाते प्रातःकाले उत्तिष्ठामः तर्हि अत्यन्तम् अन्तरङ्गं कार्यं किं भवति? दन्तधावनं, स्नानम् इत्यादिकं। तदनन्तरं किं भवति? बहिरङ्गं कार्यं, कार्यालयगमनं, अथवा अध्यापनं वा यत्किमपि अस्ति तत्सर्वं बहिरङ्गं कार्यं भवति। अन्तरङ्गं कार्यं किमस्ति? शौचादिकं, स्नानादिकम्, एतत् सर्वम् अन्तरङ्गं कार्यं। तत् कार्यं सर्वं बाधते। तदकृत्वा अन्तरङ्गं कार्यम् अकृत्वा वयं कार्यालयं न गच्छामः।
कार्यालये एव आजीविका भवति अस्माकं, परन्तु तदस्ति इति कारणेन अन्तरङ्गं कार्यम्, अन्तरङ्गस्य कार्यस्य त्यागः नैव क्रियते अस्माभिः। एवमेव यत्र निमित्ताः न्यूनाः सन्ति तादृशं कार्यं यदस्ति तत् शास्त्रे अन्तरङ्गं कार्यम् इति भवति। यत्र अपेक्षा बहूनां न भवति, अल्पापेक्षं यद्भवति तद् अन्तरङ्गं भवति। अत्र कृपोरोलः इति सूत्रस्य सञ्चारविषये अपेक्षा अस्ति वा यस्य कस्यचित् अपि इति चेत् नास्ति, कस्यापि अपेक्षा नास्ति। कृपु इति धातुश्चेद् वर्तते तस्य लवर्णस्य स्थाने लवर्णादेशो भवति इति एतावदेव अस्ति। तस्य अपेक्षा किमस्ति? केवलस्य कृप इति धातोः लवर्णस्य अस्ति, अन्यस्य कस्यचिदपि अपेक्षा नास्ति। परन्तु पुगन्तलघुपथस्य च इत्यस्य सञ्चारविषये किं किम् अपेक्षितं? सार्वधातुकम् अपेक्षितम्, अङ्गम् इत्यपेक्षितम्, इग्वर्णः अपेक्षितः, एतत् सर्वम् अपेक्षितम्, उरण्रपरः इत्यपेक्षितः, सर्वम् अपेक्षितं तत्र। अतः कृपोरोलः इति सूत्रम् अस्माभिः गुणस्य अनन्तरं यथा विधीयते तद् पूर्वमपि विधातुं शक्यते, कोऽपि बाधः नास्ति। यदि अस्माभिः पूर्वमेव अस्य सूत्रस्य सञ्चारश्चेत् क्रियते, कृपोरोलः इति सूत्रस्य सञ्चारस्य अनन्तरं यदा वयं पुगन्तलघुपथस्य इति शास्त्रं विदधामः तर्हि किं भवति? कृप् इति नास्ति इदानीं धातुः, क्लृप् इति अस्ति। कृपोरोलः इति सूत्रं पूर्वं सञ्चारयित्वा कृप् इति धातुं क्लृप् इति परिवर्तयित्वा अनन्तरं यदा शप्तिपौ विधीयते अथवा शप् त इति एतो प्रत्ययो विधीयेते तदनन्तरं विधीयमानः गुणः इदानीं ऋवर्णस्य भवति वा लृवर्णस्य भवति वा? लृवर्णस्य भवेत्। अयं लृवर्णः अज् अस्ति वा अथवा इग् अस्ति वा इति प्रश्नः आयाति। इग् इति कदा भवति? लृक् इति सूत्रे यदा लृकारस्य उपदेशं कुर्वन्ति तदा लृवर्णस्यापि इक् इति संज्ञा भवति। इको गुणवृद्धि इति सूत्रस्य सञ्चारस्य अनन्तरं तस्य बलेन लृवर्णस्यापि गुणः सिद्ध्यति, कल्प् इति सिद्ध्यति। अवगतं वा? अतः लृवर्णस्यापि इक् इति संज्ञा यथा स्यात् तेन इको गुणवृद्धि इति सूत्रस्य सञ्चारात् क्लृप् इति धातुः यदा वर्तते तस्य कल्प् इति रूपसाधने तस्य इग्रूपता अस्य इक् इति संज्ञा अस्यापि लृवर्णस्यापि यथा भवेत् इत्येवमर्थं लृक् इति सूत्रे लृकारः पठितः इति समाधातुः अभिप्रायः। अवगतं वा? ये जो लास्ट पॉइंट मुझे समझ में नहीं है, अगर कृपोरोलः सूत्र पहले करेंगे तो कृपोरोलः सूत्र को हम पहले कर देते हैं तो क्या होगा? धातु कृप ये जो रूप था उस धातु का वो बदल गया क्लृप इस रूप में। क्लृप रूप में ये जो परिवर्तित ये जो धातु है इसको हम शप्तिप से जोड़ेंगे और शप्ता आत्मनेपद से जोड़ेंगे, उसके बाद हम गुण को करेंगे तो पुगन्तलघुपथस्य च गुण तो वही होगा जहां पर इग् वर्ण होगा। इग् वर्ण किसको है? इग् ये जो संज्ञा है ये किन वर्णों का है? ये है ई उ ऋ इतने ही वर्णों का। अगर इस सूत्र में लृकार को हम नहीं पढ़ेंगे, लृक इति सूत्र में हम लृकार को हटा देते हैं, केवल ऋ इतना इस वर्ण को ही पढ़ेंगे तो क्या होगा? ऋकार को इक संज्ञा होगी परंतु लृ ये जो वर्ण है इसको इक संज्ञा नहीं होती। अगर लृवर्ण को इक ये संज्ञा अगर नहीं है तो इको गुण वृद्धि बल के उसके बलबूते पे जो होने वाला जो गुण है वो यहाँ नहीं हो पाता। हाँ, तो उसको लृकार को भी हम इक संज्ञा प्रदान करने के लिए हमने क्या कर दिया? इसको लृवर्ण का उपदेश लृक सूत्र में कर दिया है। हाँ, तो ये समाधाता का हाँ, सही प्रक्रिया तो यही है। हाँ, सही प्रक्रिया तो यही है। कृपोरोलः पहले ही करना चाहिए ना, सबसे पहले करना चाहिए। जी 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 जी। सही प्रक्रिया तो वही है। इस स्लाइड में वो रुवर्ण वो प्रत्याहार में आने के लिए वो जस्ट रीजनिंग दे रहे हैं, इसमें कारण बता रहे हैं स्लाइड में। जी जी जी। तो ये प्रक्रिया है।
ये समाधाता का ये समाधान है कि लृक सूत्र में लृवर्ण का उपदेश हमने क्यों किया है। इसके ऊपर आक्षेपता अस्य उपरि अस्य समाधातुः उपरि आक्षेपः पुनः कः इति चेत् अयं कृपोरोलः इति सूत्रः योऽयम् इति सूत्रं यद् वर्ण्यते भवतः तत् सूत्रं कुत्र अस्ति? असिद्धकाण्डे अस्ति खलु। असिद्धकाण्डे विद्यमानं सूत्रं सिद्धकाण्डस्य प्रति असिद्धत्वात् तस्य लृ इति आदेशे कृते अपि तस्य असिद्धत्वात् ऋकाररूपेण एव खलु पश्यति। पुगन्तलघूपथस्य च इति सूत्रस्य कृते कृपोरोलः अस्ति वा नास्ति वा? नास्ति। नास्ति यदि कृपोरोलः इति सूत्रं नास्ति एव पुगन्तलघूपथस्य च इति सूत्रस्य कृते, तर्हि पुगन्तलघूपथस्य च किं पश्यति धातुमध्ये? ऋकारमेव पश्यति। ऋकारस्य इक् इति संज्ञा अस्ति वा नास्ति वा? अस्ति। अस्ति। तर्हि ऋकारं भावयति, ऋकारमस्ति इति कृत्वा तस्य गुणो भवति। तदनन्तरं पुनः कृपोरोलं सञ्चारयन्तु भवन्तः। न त्वं सिद्ध्यति खलु, किमर्थम् उपदेशं करोति भवान् इति प्रश्नः पुनः। कृपोरोलः इति सूत्रं यदस्ति तत् सूत्रम् असिद्धकाण्डे पठितम्। तस्य असिद्धकाण्डे पठितत्वात् पुगन्तलघूपधस्य च इति सूत्रस्य कृते तत् सूत्रम् असिद्धं वर्तते। इत्युक्ते तत् सूत्रं नास्ति इत्येव पुगन्तलघूपधस्य च इति सूत्रस्य कृते। यदि कृपोरोलः इति सूत्रं नास्ति एव तर्हि कृप् इति धातोः योऽयं ऋकारः स लृकारेण न परिवर्तितः इत्येव। ऋ इत्येव अस्ति, न तु लृ इति जातम्। ऋकारः लृकाररूपेण न परिवर्तितः इति कृत्वा ऋकारस्यैव गुणः भवति। ऋ इति वर्णस्य गुणे जाते कर्प् इति भवति। कर्प् इति जाते पुनः कृपोरोलं सञ्चारयन्तु, कल्पते इति भवति। पुगन्तलघूपधस्य च इति सूत्रस्य कृते ऋकारः अथवा लृकारः अपेक्षितः नास्ति, लृकारः नापेक्षितः, ऋकारेणैव इष्टं सिद्ध्यति इति कृत्वा पुनः प्रश्नकर्ता किं करोति? पुनः आक्षिपति समाधातुः प्रति। समाधातारं किं वदति? अरे भवता अयं लृवर्णस्योपदेशः एतदर्थम् अपेक्षितः इति कृत्वा योऽयं पूर्वम् उपन्यासः कृतः। किमिति? कृपोरोलः इति अन्तरङ्गं कार्यम्, अन्तरङ्गस्य कार्यस्य पूर्वं सञ्चारः भवति, कार्यस्य पूर्वं सञ्चरणं भवति इति कृत्वा कृप् इति धातुः क्लृप् इति रूपेण परिवर्त्यते। क्लृप् इति परिवर्त्यते जाते पुगन्तलघूपधस्य इति सूत्रस्य कृते इग्वर्णस्य अपेक्षा वर्तते। इग्वर्णः यदि लृवर्णः न स्यात्, इक् इति संज्ञा यदि लृवर्णस्य न भवति तर्हि तस्य गुणः नैव शक्यते कर्तुम् इति कृत्वा लृवर्णस्य उपदेशः भवतु लृलृक् इति सूत्रे इति भवता यदुक्तं तत् न्याय्यं नास्ति। तत् सर्वथा परिगणनं तस्य भवतः समाधानं, भवता यद् दीयते समाधानं तत् सर्वथा शिष्टं समाधानं नास्ति। कुतः इति चेत् अन्यथापि कर्तुं शक्यते। कल्पते इति शब्दप्रक्रिया तावत् अन्यथापि कर्तुं शक्यते। कृपोरोलः इति सूत्रं यदस्ति तत् सूत्रम् असिद्धकाण्डे पठितं, तस्य असिद्धत्वात् पुगन्तलघूपधस्य च इति सूत्रं ऋकारे सञ्चरति। ऋकारस्य इक् संज्ञा अस्ति इति कारणेन ऋकारे ऋकारस्यैव गुणे कृते कर्प् इति भवति। तस्य रेफस्य लत्वम् अनन्तरमपि कर्तुं शक्यते कृपोरोलः इति सूत्रेण। कल्पते इति एवमपि कर्तुं शक्यते। अतः लृवर्णस्य उपदेशः मास्तु। अवगतं वा? आं महोदय। हा, एवं च अत्र स्वरः कथम् इति चेत् ऋकारः कथमासीत्? उदात्तः आसीत्। तस्य स्थाने योऽयं लृकारः आदेशो भवति, सोऽपि कथं भवेत्? उदात्तः भवेत्। कदा? यदि लृकारस्यापि अच्त्वं स्यात्। अच्त्वसिद्धिः कदा भवति? यदा लृकारः
ऋलृक् इति सूत्रे पठितो भवति तदा अवगतं वा? अच्कार्यं यदस्ति तत्र स्वरविषयकं कार्यं वर्तते। ऋवर्णः उदात्तः आसीत्, तस्य स्थाने योजं विधीयमानः लृकारः सोऽपि उदात्तगुणयुक्तः स्यात्। स उदात्तः कदा भवति? यदा लृकारः ऋलृक् इति सूत्रे पठितो भवति, तदा एव तस्य लृकारस्यापि अच् इति संज्ञा भवति। तस्य अच्त्वात् उदात्तः इति संज्ञा तस्यापि लृकारस्य भवति। अवगतं वा? एतदर्थम् अत्र लृकारः पठनीयः सूत्रे, अथवा मास्तु इति पुनः तस्य उपरि आक्षेपः। तस्य असिद्धत्वात्, कृपोरोलः इत्यस्य असिद्धत्वात् असिद्धकाण्डे पठितस्य अत्र किमपि अच्कार्यं यदस्ति तत् सर्वं सिद्धकाण्डे पठितत्वात् तस्य पूर्वत्र सिद्धम् इति असिद्धत्वात् इष्टं सिद्धं भवति। ऋकारमेव मत्वा सर्वम् अच्कार्यं सिद्ध्यति इति वक्तुराशयः। अवगतं वा? अत्र कृपोरोलः इति लत्वस्य असिद्धत्वात् धातोः इति अन्तोदात्तस्वरः ऋकारस्य भविष्यति इति न दोषः न इति दोषारोपः। ऋकारे लृकारे वा न कश्चिद् विशेषः इति समाधानम्। इदानीं पुनः अत्र पश्यामः। कृपु इति धातोः अस्ति, तस्य धातोः ऋकारस्य स्थाने उदात्तः अस्ति, ऋकारः उदात्तः अस्ति। तस्य ऋकारस्य स्थाने यदा लृकारादेशः क्रियते सोऽपि उदात्तगुणयुक्तः स्यात्। कदा भवति अयं लृकारोऽपि उदात्तः? यदा लृकारस्यापि अच्त्वम् अस्ति। लृकारः यदि अच् भवति तदा एव लृकारस्य स्थाने विधीयमानः लृकारः सोऽपि अच् भवति। अच्त्वात् उदात्तः इति संज्ञा लृकारस्यापि भवति। इदानीं वदति सः कृपोरोलः इति सूत्रस्य असिद्धत्वात् अत्र ऋकारे वा लृकारे वा कश्चन विशेषः नास्ति। लृकारस्य असिद्धत्वात् ऋकारं पश्यति, ऋकारः अज अस्ति एव, तस्यैव उदात्तः भवति। अवगतं वा? एवमेव कल्पनम् इत्यपि अस्ति। कल्पनम् कल्पनम् इत्यत्र किं किमस्ति? कृपुसामर्थ्ये इति धातुः ल्युट् इति प्रत्ययः। ल्युट् इति प्रत्ययस्य युवोरनाको इति सूत्रात् अनादेशः। तस्य कृप् इति धातोः ऋकारस्य लृकारादेशः कृपोरोलः इति लत्वम्। तदनन्तरं पुगन्तलकोपधस्य च इति सूत्रेण गुणः। तस्य गुणे कर्तव्ये इको गुणवृद्धि इति सूत्रस्य सञ्चारः, परिभाषा सञ्चारः। इकः स्थाने विधीयमानः गुणः। कल्पनं कृप धातोः लृकारस्य गुणः भवति कल्प इति भवति, कल्पनम् इति। अत्र सर्वं प्रक्रिया सिम्पल् प्रक्रिया अस्ति, किमपि जटिलता अस्मिन् अस्यां प्रक्रियायां नास्ति। जटिलता अस्मिन् नास्ति। कल्पनम् इति इष्टं सिद्धं भवति। अत्र कः चर्चा इति चेत् अत्र लत्वम् यदस्ति तस्य असिद्धत्वात् ऋकारस्य एव गुणः, पुनः लत्वे न कश्चित् दोषः। अत्रापि तथैव कृप् इति धातुः अस्ति, कृप् इति धातोः स्थाने कृपोरोलः इति सञ्चारितो भवति। कृप् धातुः इदानीं क्लृप् इति रूपेण परिवर्त्यते। क्लृप् इत्यत्र लृकारः इग् अस्ति वा नास्ति वा इति चेत् नास्ति। ऋलृक् इति सूत्रे यदा लृकारं पठामः तदा लृकारस्यापि इक् इति संज्ञा आपतति। संज्ञायां सत्याम् इक् संज्ञायां सत्याम् इको गुणवृद्धि इति सूत्रबलात् पुगन्तलकोपधस्य इति सूत्रेण गुणः तेन कल्पनम् इति इष्टं सिद्धं भवति। अतः अत्र लृकारोपदेशः कर्तव्यः इति लृकारोपदेशस्य प्रयोजनवादी वदति। तं पुनः परिशङ्कते
सः वदति मास्तु अत्रापि पूर्वं यथा अस्माभिः वादः कृतः तथैव अत्रापि कृपोरोलः इति सूत्रस्य सिद्धत्वात् यत् कार्यम् अपेक्षितं गुणरूपं कार्यं तत् ऋकारस्यापि भवति। ऋकारस्य गुणे कृते कर्प् इति जाते पुनः लत्वं साधयितुं शक्नुमः। कल्पनम् इति इष्टं सिद्धं भवति लृकारस्य अनुपदेशे अपि। लृकारस्य उपदेशनं नापेक्षितं विनापि लृकारस्य उपदेशेऽपि कल्पनम् इति शब्दं साधयितुं शक्नुमः इति। अवगतं वा? एवम् अतः उच्यते अच्रूपं यत् कार्यमस्ति तत् सर्वं सिद्धकाण्डे अस्ति इति नास्ति। पराण्यपि अच्कार्याणि सन्ति। कृपोरोलः इति सूत्रस्य अनन्तरं यानि अच्कार्याणि सन्ति तदर्थम् एतत् सर्वम् अपेक्षितं। लत्वविधानानि यानि पराणि अच्कार्याणि तानि लृकारे यथा स्युः इति लृकारोपदेशः कृतः। कृपोरोलः इति सूत्रस्य अनन्तरं कृपोरोलः इति सूत्रं कुत्र अस्ति? अष्टमाध्यायस्य द्वितीये पादे षोडशतमं सूत्रं। तस्य अनन्तरं यानि सूत्राणि सन्ति, तस्मादनन्तरं यानि सूत्राणि सन्ति तेषु यानि अच्कार्याणि सन्ति तेषां कृते इदं सूत्रं सिद्धमेव खलु। तेषु सिद्धेषु सत्सु तत्र अस्य सिद्धत्वात् तत्र विधीयमानं कार्यमस्ति तत्र लृकारस्य आवश्यकमस्ति, अच्त्वं स्यात् तस्य। अतः तदर्थम् अत्र लृकारोपदेशः करणीयः। लत्वविधानानि यानि पराणि अच्कार्याणि तानि लृकारे यथा स्युः इति लृकारोपदेशः कृतः। कानि पुनः तानि कार्याणि कानि इति चेत् प्लुतः स्वरितः द्विर्वचनम्। लृवर्णस्य प्लुतः क्रियते, तस्य स्वरितत्वं क्रियते, तस्य द्विर्वचनं च क्रियते। एतत् सर्वं तत्र सिद्धकाण्डे पठितानि कार्याणि। एतेषां कृते लृकारस्य अच्त्वम् अपेक्षितं। तदर्थम् अयम् उपदेशः इति वर्णयति। प्लुतः तावत् क्लृप्तशिखः इति, स्वरितः प्रक्लृप्तः, द्विर्वचनं क्लृप्तः क्लिप्तवान् इति। एतद् एकैकशः अद्यैव पठामः वा अथवा अनन्तरकक्षायां पठामः, अनन्तरे वर्गे कुर्मः वा यथा भवन्तः वदन्ति। समयः भवताम् अस्ति वा? अनन्तरे एव पठामः। यतोहि तत्र वक्तव्यं किमपि अस्ति, पुनः स्वप्रक्रिया अस्ति। भवतु। अग्रिमकक्षा तावत् आगामि बुधवासरे भवति, तदा एव कुर्मः। लृवर्णस्य यत् प्रयोजनम् इदानीम् अन्वाख्यायते लृवर्णस्य, तदनन्तरं आगामिकक्षायाम् आगामिवर्गे कुर्मः, आगामिनि वर्गे। भवतु वा? भवतु। अत्र प्रष्टव्यं किमपि अस्ति वा? अद्य यद्यद् आसीत् तेषु प्रष्टव्यं किमपि अस्ति वा? भवतु। अस्तु तर्हि लत्वविधानं यदस्ति कृपोरोलः इति सूत्रे यत् लत्वं विधीयते तस्य सूत्रस्य अनन्तरं, तस्मात् सूत्रात् अनन्तरं यानि सूत्राणि यत्र अच्कार्याणि विद्यन्ते तेषां कृते लृक् इति सूत्रे लृकारस्य उपदेशः अपेक्षितः। यदर्थम् अत्र उपदेशः क्रियते इति कृत्वा समाधानम् अग्रे वक्ष्यमाणं वर्तते। तत् पश्यामः अग्रे। भवतु वा? अद्य समापयामः।